350 सर्गः पावकशैत्यम् तस्य तद्वचनं श्रुत्वा दशग्रीवो महात्मनः देशकालहितं वाक्यं भ्रातुरुत्तरमब्रवीत् सम्यगुक्तं हि भवता दूतवध्या विगर्हिता अवश्यं तु वधादन्यः क्रियतामस्य निग्रहः कपीनां किल लाङ्गूलम् इष्टं भवति भूषणं तदस्य दीप्यतां शीघ्रं तेन दग्धेन गच्छतु ततः पश्यन्त्विमं दीनम् अङ्गवैरूप्यकर्षितं समित्रज्ञातयः सर्वे बान्धवाः ससुहृज्जनाः आज्ञापयद्राक्षसेन्द्रः पुरं सर्वं सचत्वरम् लाङ्गूलेन प्रदीप्तेन रक्षोभिः परिणीयताम् तस्य तद्वचनं श्रुत्वा राक्षसाः कोपकर्कशाः वेष्टयन्ति स्म लाङ्गूलं जीर्णैः कार्पासकैः पटैः संवेष्ट्यमाने लाङ्गूले व्यवर्धत महाकपिः शुष्कमिन्धनमासाद्य वनेष्विव हुताशनः तैलेन परिषिच्याथ तेऽग्निं तत्रावपातयन् लाङ्गूलेन प्रदीप्तेन राक्षसां स्थानपातयत् स तु रोषपरीतात्मा बालसूर्यसमाननः लाङ्गूलं सम्प्रदीप्तं तत् दृष्ट्वा तस्य हनूमतः सहस्त्री बालवृद्धाश्च जग्मुप्रीता निशाचराः स भूयः सङ्गतैः क्रूरैः राक्षसैर्हरिसत्तमः निबद्धः कृतवान् वीरः तत्कालसदृशीं मतिं कामं खलु न मे शक्ता निबद्धस्यापि राक्षसाः छित्त्वा पाशान् समुत्पत्य हन्यामहमिमान् पुनः यदि भर्तृहितार्थाय चरन्तं भर्तृशासनात् बध्नत्येते दुरात्मानो न तु मे निष्कृतिः कृता सर्वेषामेव पर्याप्तो राक्षसानामहं युधि रामस्य किं तु प्रीत्यर्थं विषहिष्येऽहमीदृशं लङ्काचारयितव्या वै पुनरेव भवेदिति रात्रौ न हि स दृष्टा मे दुर्गकर्मविधानतः अवश्यमेव द्रष्टव्या मया लङ्का निशाक्षये कामं बन्धैश्च मे भूयः पुच्छस्योद्दीपनेन च पीडां कुर्वन्तु रक्षांसि न मेऽस्ति मनसः श्रमः ततस्ते संवृताकारं सत्त्ववन्तं महाकपिं परिगृह्य ययुर्हृष्टा राक्षसाः कपिकुञ्जरम् शङ्खभेरीनिनादैश्च घोषयन्तः स्वकर्मभिः राक्षसाः क्रूरकर्माणः चारयन्ति स्म तां पुरीम् अन्वीयमानो रक्षोभिः ययौ सुखमरिन्दमः हनूमांश्चारयामास राक्षसानां महापुरीम् अथा पश्यद्विमानानि विचित्राणि महाकपिः संवृतान् भूमिभागांश्च सुविभक्तांश्च चत्वरान् वीथीश्च गृहसम्बाधाः कपिशृङ्गाटकानि च तथा रथ्योपरथ्याश्च तथैव च गृहान्तरान् गृहांश्च मेघसंकाशान् ददर्श पवनात्मजः चत्वरेषु चतुष्केषु राजमार्गे तथैव च घोषयन्ति कपिं सर्वे चारयित्येव राक्षसाः स्त्रीबालवृद्धा निर्जग्मुः तत्र तत्र कुतूहलात् तं प्रदीपितलाङ्गूलं हनुमन्तं दिदृक्षवः दीप्यमाने ततस्तस्य लाङ्गूलाग्रे हनूमतः राक्षस्यस्ताविरूपाख्यः शंशुरदेव्यास्तदप्रियम् यस्त्वया कृतसंवादः सीते ताम्रमुखः कपिः लाङ्गूलेन प्रदीप्त
तेन स एष परिणीयते श्रुत्वा तद्वचनं क्रूरम् आत्मापहरणोपमम् वैदेही शोकसंतप्ता हुताशनमुपागमत् मङ्गलाभिमुखी तस्य सा तदासीन्महाकपेः उपतस्ते विशालाक्षी प्रयता हव्यवाहनम् यद्यस्ति पतिशुश्रूषा यद्यस्ति चरितं तपः यदि वास्त्येकपत्नीत्वं शीतो भव हनूमतः यदि कश्चित् अनुक्रोशः तस्य मय्यस्ति धीमतः यदि वा भाग्यशेषो मे शीतो भव हनूमतः यदि मां वृत्तसम्पन्नां तत्समागमलालसाम् स विजानाति धर्मात्मा शीतो भव हनूमतः यदि मां तारयेदार्यः सुग्रीवः सत्यसङ्गरः अस्माद्दुःखाम्बुसंरोधात् शीतो भव हनूमतः ततस्तीक्ष्णार्चिरव्यग्रः प्रदक्षिणशिखो नलः जज्वालमृगशाबाक्ष्याः शंसन्निव शिवं कपेः हनुमज्जनकश्चापि पुच्छानलयुतो निलः ववौ स्वास्थ्यकरो देव्याः प्रालेयानिलशीतलः दह्यमाने च लाङ्गूले चिन्तयामास वानरः प्रदीप्तोऽग्निरयं कस्मात् न मां दहति सर्वतः दृश्यते च महाज्वालो न करोति च मे रुजम् शिशिरस्येव सम्पातो लाङ्गूलाग्रे प्रतिष्ठितः अथवा तदिदं व्यक्तं यद्दृष्टं प्लवता मया रामप्रभावादाश्चर्यं पर्वतः सरितां पतौ यदि तावत् समुद्रस्य मैनाकस्य च धीमतः रामार्तं सम्भ्रमस्तादृक् किमग्निर्न करिष्यति सीतायाश्चानृशंस्येन तेजसा राघवस्य च पितुश्च मम सख्येन न मां दहति पावकः भूयः स चिन्तयामास मुहूर्तं कपिकुञ्जरः उत्पपाताथ वेगेन ननाद च महाकपिः पुरद्वारं ततः श्रीमान् शैलशृङ्गमिवोन्नतम् विभक्तरक्षःसम्बाधम् आससादानिलात्मजः स भूत्वा शैलसंकाशः क्षणेन पुनरात्मवान् ह्रस्वतां परमां प्राप्तो बन्धनान्यवशातयत् विमुक्तश्चाभवत् श्रीमान् पुनः पर्वतसन्निभः वीक्षमाणश्च ददृशे परिघं तोरणाश्रितं सतं गृह्य महाबाहुः कालाय सपरिष्कृतं रक्षिणस्तान् पुनः सर्वान् सूदयामास मारुतिः सतान्निहत्वा रणचण्डविक्रमः समीक्षमाणः पुनरेव लङ्कां प्रदीप्तलाङ्गूलकृतार्चिमाली प्रकाशतादित्य इवार्चिमाली इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये 24सहस्रिकायां संहितायां सुन्दरकाण्डे पावकशैत्यं नाम 53 सर्गः।